ओम मुनित्रयं नमस्कृत्य तृप्तिः परिभाव्य च वैयाकरण सिद्धांत कौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। गतपाठे अस्माभिः यद्यत् पठितं तदेकवारं स्मरामः। द्वन्द्व समास प्रकरणे वयं स्मः। समासेषु अन्तिमः समासः तुरीयश्च। तुरीयो नाम चतुर्थः। गतपाठः द्वितीयः पाठः आसीत्। चार्थे द्वन्द्वः इति सूत्रस्य अवशिष्टः विचारः अस्माभिः कृतः। विशिष्य तत्र चार्थे द्वन्द्वः इति सूत्रं प्रति अनेकपदस्य अनुवर्तनस्य प्रयोजनं होतृभोतृनेष्ठोद्गातारः अथवा होतापोतानेष्ठोद्गातारः इति प्रयोगे दृष्टः। तस्य प्रयोजनं दृष्टं तत्र। ततः अस्माभिः द्वन्द्वसमासे पूर्वनिपातव्यवस्थायाः आरम्भः कृतः वर्तते। अन्येषां समासानाम् अपेक्षया द्वन्द्वसमासे पूर्वनिपातव्यवस्था, उपसर्जनस्य पूर्वनिपातत्वम् अथवा कस्य पूर्वनिपातः भवति इति एषा व्यवस्था भजते किञ्चन वैशिष्ट्यम्। तस्मिन्नेव क्रमे अस्माभिस्तत्र तावत् एकं सूत्रं पठितं, राजदन्तादिषु परम् इति। राजदन्तादिगणे केचन शब्दाः पठिताः, राजदन्तादिगणः एव पठितः। तस्य च सूत्रस्य अर्थः तत्र दृष्टः। यत् एषु अर्थात् राजदन्तादि गणपठितेषु शब्देषु पूर्वप्रयोगार्हं परं स्यात् इति। तत्र उदाहरणं दृष्टं, दन्तानां राजा राजदन्तः इति। पुनश्च प्रसंगवशात् षष्ठीसमासस्य उदाहरणम् अत्र एकम् उदाहृतं। प्रथममेव पदं, प्रथमः एव शब्दः राजदन्तादिगणे पठितः भवति इति कृत्वा वस्तुतः राजदन्तादिषु परम् इत्यस्य सूत्रस्य सम्बन्धः द्वन्द्वसमासेन सह अपि वर्तते। कुतः? यतः राजदन्तादिगणे द्वन्द्वसमासस्य पदानामपि व्यवस्था उक्ता वर्तते। अतः तद्विषये एकमुदाहरणं व्याख्यात्र आदौ दत्तं। किं? विश्वक्सेनार्जुनौ इत्यत्र अजाद्यदन्तम् इति अर्जुनशब्दस्य पूर्वनिपाते प्राप्ते परनिपातः इति पठिष्यते सूत्रं। किम्? अजाद्यदन्तम्। तेन अर्जुनशब्दस्य पूर्वनिपातः प्राप्तः आसीत्, परन्तु गणे पाठसामर्थ्यात् अजाद्यदन्तः अर्जुनशब्दः परतः एव पठ्यते, न तु पूर्वं पठ्यते। एतदर्थं तस्मिन् गणे पठितानां शब्दानाम् अस्ति किञ्चन वैशिष्ट्यम्। भवतु नाम। इदानीं वयम् अग्रे प्रविशामः, अग्रिमान् विचारान् पश्यामः। किं कथयति अग्रे चेत्, पठ्यते, वचनं पठ्यते, वार्तिकत्वेन वचनं पठ्यते। मूले किं? धर्मादिष्वनियमः इति। वचनमिदं वार्तिकत्वेनपि पठ्यते, अपि च गणपाठे अपि अस्ति। गणपाठे नाम राजदन्तादिषु परम् इति। राजदन्तादिगणः यः अस्माभिः प्रातः पठितः, तत्रापि इदं गणसूत्रं वर्तते इति। तत्र अस्ति वा इति एकवारं दृष्टिपातः कर्तव्यः अस्ति।
धर्मादिषु अनियमः राजदन्तः अग्रे वणं लिप्तवासितम् धर्मार्थौ कामार्थौ अर्थशब्दौ अर्थधर्मौ अर्थकामौ वैकारिमतं गाजवाजम् इति अस्ति। चित्रस्वाति मम सविधे यः राजदन्तादिगणः अस्ति तस्मिन् गणे तु इदं सूत्रं न दृश्यते। अस्तु, मम सविधे गणपाठान्तरमपि अस्ति। गणपाठस्यापि द्वित्राः पाठाः सन्ति, अतः अपरस्मिन् पाठे पश्यामि एकक्षणम्। अर्थशब्दौ अर्थधर्मौ अर्थकामौ वैकारिमतं धर्मार्थौ कामार्थौ। सत्यं न साक्षात् सूत्रं न पठितं, परन्तु सूत्रगतः अभिप्रायः एषः उक्तः अस्ति। कः? सूत्रगतः न। पश्यन्तु, गणपाठे शब्दः दृश्यते। कः? धर्मार्थौ, अपि च अर्थशब्दौ अथवा अर्थधर्मौ। धर्मार्थौ इत्यपि दृश्यते, अर्थधर्मौ इत्यपि दृश्यते। नाम एकत्र गणपाठे एव धर्मशब्दस्य पूर्वनिपातः दृश्यते, अर्थशब्दस्य परनिपातः दृश्यते। पुनः अपरत्र तत्रैव गणपाठे अर्थशब्दस्य पूर्वनिपातः दृश्यते, धर्मशब्दस्य परनिपातः दृश्यते। प्रायः एतादृशं भेदमेव पुरस्कृत्य तत्र इदं वचनं वार्तिकत्वेन भाष्ये पठितं स्यात्, अथवा गणस्य अभिप्रायः एषः अस्ति इति कृत्वा क्वचित् गणपाठेषु इदं सूत्रत्वेन अपि पठितं स्यात्। इदं वचनं किं? धर्मादिषु नियमः। नाम धर्मादयः ये शब्दाः पठिताः सन्ति समस्तपदत्वेन राजदन्तादिगणे, तेषु अनियमः अस्ति। नाम यः कोऽपि पूर्वं भवितुम् अर्हति, यः कोऽपि परः भवितुम् अर्हति। तथैव च दृश्यमानमपि अस्ति तत्र। एकत्र धर्मार्थौ दृश्यते, अपरत्र अर्थधर्मौ इति दृश्यते। पुनः कामार्थौ एकत्र दृश्यते, पुनः अपरत्र अर्थकामौ इत्यपि दृश्यते। अतः एतादृशान् शब्दान् मनसि कृत्य एवं रीत्या निर्णयः स्वीकृतः, धर्मादिषु अनियमः इति। एवं खलु? भवतु। वार्तिकत्वेन अस्य पाठः अस्ति वा न वा इति एतदर्थम् एकवारम् अस्माभिः महाभाष्यं द्रष्टव्यम्। राजदन्तादिषु परम् इत्यत्र एव प्रायः तत्र स्यात्, अतः कृत्वा एव मूले अत्र वार्तिकत्वेन पाठः कृतः स्यात्। तत्रैव गणसूत्ररूपेणापि क्वचित् अस्य दर्शनं जायमानं स्यात् क्वचित् पाठेषु, अतः कृत्वा एव व्याख्याता कथयन्नस्ति किं गणसूत्रमिदं, नाम इदं गणसूत्रं वर्तते इति। मम सविधे तावत् राजदन्तादिगणः यः वर्तते तस्मिन् तु अयं पाठः नास्ति दृश्यमानः। भवतु, तर्हि इदं वार्तिकं वा भवतु, गणसूत्रं वा भवतु, अर्थः कः इति चेत् अर्थः अग्रे उच्यमानः अस्ति। किम्? अजाद्यदन्तशब्दस्य पूर्वनिपातनियमे प्राप्ते तद् अनियमः वक्तव्यः इत्यर्थः। नाम तादृशः कश्चन शब्दः, यः शब्दः अजादिः अपि वर्तते, अदन्तोऽपि वर्तते। यद्यपि अजाद्यदन्तम् इति सूत्रम् अग्रे पठिष्यते अस्माभिः विस्तरेण। एकक्षणम्। धर्मादिषु नियमः। नैव इदम् अयं सूत्रार्थः तस्य नास्ति। अजाद्यदन्तस्य इति कुत्र उच्यते? सा पङ्क्तिः मया क्व पठिता चेत् आकृतिगणोऽयं हरिहरौ इति द्वन्द्वे घी सूत्रानन्तरम् अजाद्यदन्तमिति आगमिष्यति। सः यः सूत्रार्थः मया पठितः, सः सूत्रार्थः तु अजाद्यदन्तस्य
वर्तते वा इति एकवारं न सम्यगेव पठितं पश्यन्तु तत्र व्याख्यायां पश्यन्तु धर्मादिष्वनियम इत्युक्तं खलु अग्रे उक्तं व्याख्यात्र किं गणसूत्रमिदं नाम इदं गणसूत्रं वर्तते ततः अग्रे किम् उक्तम् अन्यतरस्य पूर्वनिपातः इत्यर्थः नाम धर्मादिषु राजदन्तादिगणे अपि धर्मादयः ये शब्दाः सन्ति पठिताः तेषु तत्र अन्यतरस्य पूर्वनिपातः भवितुम् अर्हति नाम कस्यचिदपि एकस्य पूर्वनिपातः भवितुम् अर्हति तत्र एकस्य एव कस्यचित् शब्दविशेषस्य पूर्वनिपातः भवेत् इति नास्ति उदाह्रियते किम् अर्थधर्मौ मूले अर्थधर्मौ इति उदाहृतं गणे पठितः अस्ति अयं शब्दः एवं खलु कः सूत्रार्थः पश्यन्तु अजाद्यदन्तशब्दस्य पूर्वनिपातनियमे प्राप्ते एषा पङ्क्तिः मया पूर्वं पठिता आसीत् अधुना तत्र विचारं सूक्ष्मतया कुर्मः अजाद्यदन्तशब्दस्य पूर्वनिपातनियमे प्राप्ते केन सह नियमः क्रियते इति चेत् अग्रे सूत्रं पठिष्यते अस्माभिः अचिरादेव किं सूत्रम् अजाद्यदन्तम् इति अजादि यद्भवति अदन्तं च यद्भवति तस्य पूर्वनिपातः भवति इत्यर्थः अतः अजाद्यदन्तशब्दस्य पूर्वनिपातनियमे प्राप्ते धर्म अर्थौ इत्यत्र पश्यन्तु तत्र अर्थशब्दः यः वर्तते सः अजाद्यदन्तः वर्तते अतः तस्य एव पूर्वनिपातः स्यात् इति अजाद्यदन्तम् इत्यनेन उच्यते कुतः अजादित्वमपि वर्तते अर्थशब्दस्य अदन्तत्वमपि वर्तते परन्तु तस्य एव पूर्वनिपातः स्यात् तर्हि तु धर्मार्थौ इति प्रयोगः न सेत्स्यति अर्थधर्मौ इत्येव प्रयोगः सेत्स्यति एवं किल अतः अजाद्यदन्तशब्दस्य पूर्वनिपाते प्राप्ते तत् अनियमः वक्तव्यः इत्यर्थः नाम तस्य पूर्वनिपातत्वे अनियमः वक्तव्यः कुतः यतः अजाद्यदन्तः यः शब्दः नास्ति हलाद्यदन्तः यः शब्दः वर्तते तत्र पठितः राजदन्तादिगणे तस्यापि राजदन्तादिषु अपि धर्मादिषु इति स्पष्टता भवतु धर्मार्थौ इत्यादिषु तर्हि धर्म इति शब्दस्यापि पूर्वनिपातः भवतु तदर्थं धर्मादिष्वनियमः इति नियमः क्रियते एवं खलु एवमेव अग्रिमम् उदाहरणं पश्यन्तु धर्मार्थौ उभयत्र विग्रहः कथम् अर्थधर्मौ इत्यत्र विग्रहः कथम् अर्थश्च धर्मश्च अर्थधर्मौ एवमेव धर्मार्थौ इत्यत्र विग्रहः कथम् धर्मश्च अर्थश्च धर्म अर्थौ समासः च अर्थे द्वन्द्वः इत्यनेन प्रातिपदिकसंज्ञा सुब्लुक् अग्रिमं कार्यं भवन्तः जानन्ति एव एकत्र अर्थशब्दस्य पूर्वनिपातः अपरत्र धर्मशब्दस्य पूर्वनिपातः धर्मादिष्वनियमः इति वार्तिकबलात् अथवा इति गणसूत्रबलात् इति समीचीनम् एवमेव मया अन्यः अपि एकः शब्दः दर्शितः आसीत् भवतां कृते तत्र धर्मादिषु नाम गणपाठे धर्मार्थौ यतः पठितौ ततः अयं नियमः आरभ्यते कामार्थौ इत्यस्ति तत्रैव अग्रे भवन्तः पश्यन्ति यदि अर्थकामौ इत्यपि अस्ति धर्मार्थौ इत्यतः पूर्वं शब्दार्थौ इत्यपि वर्तते तत्रैव अर्थशब्दौ इत्यपि अस्ति अतः शब्दार्थौ इत्यपि शब्दः धर्मादिगणे एव अन्तर्भाव्यः एवमेव शब्दार्थौ अर्थशब्दौ धर्मार्थौ अर्थधर्मौ कामार्थौ अर्थकामौ एतेषु अन्यतरस्य पूर्वनिपातः ज्ञातव्यः नाम एकस्य एव अजाद्यदन्तस्य एव पूर्वनिपातः स्यात् इति नास्ति नियमः परन्तु केषां राजदन्तादिगणे पठितानां
दीनां शब्दानाम् एव तत्रैव अयम् अनियमः क्रियते इत्यपि न विस्मर्तव्यम्। भवतु अग्रे कथयति, किं कथयति पश्यन्तु। निपात्यते इति मूले द्रष्टव्यं तदर्थं। मूले किं कथयति? दंपती, जंपती, जायापती एतेपि शब्दाः तस्मिन् गणे एव पठिताः सन्ति। प्रातः अस्माभिः गतपाठे अस्माभिः पठिताः इमे शब्दाः। तर्हि कथयति जाया शब्दस्य जंभावः दंभावश्च वा निपात्यते, विकल्पेन निपात्यते इत्यर्थः खलु। तर्हि आदौ एतेषां रूपाणां सिद्धिमेव पश्यामः। दंपती, जंपती, जायापती इति कथम्? दंपती इति पदस्य कथं विग्रहः? जाया च पतिश्च एवं रीत्या विग्रहः भवति। तत्र अलौकिक विग्रहः जायासु पतिसु। चार्थे द्वन्द्वः समासः प्रातिपदिकसंज्ञा सुब्लुक्। किमवशिष्टं? जायापति। इदं जायापति इत्यवस्थायां तत्र पति इति शब्दः यः वर्तते तस्य पूर्वनिपातः न भवति, जाया इत्यस्य एव पूर्वनिपातः भवति। समीचीनम्। सूत्रे निपातनवशात् अतः सूत्रे एवं रीत्या पाठवशात्। अपि च सूत्रे दंपती इति शब्द पाठ सामर्थ्यादेव जाया शब्दस्य दम भावः अपि निपात्यते। दम इति दम दम इति कस्य स्थाने सः आदेशः निपात्यते? जाया शब्दस्य स्थाने, गणे पाठ सामर्थ्यादेव। अतः जाया शब्दस्य स्थाने दम भाव निपातनेन जाया शब्दः अपगतः भवति, तस्य स्थाने दम इति आगच्छति। प्रकृते इतरेतरयोगद्वन्द्वः अस्ति, अतः तत्र प्रथमा विभक्तेः द्विवचनान्तः प्रयोगः श्रूयते दंपती इति। यथा पति शब्दस्य द्विवचनान्ते पति इति प्रयोगः भवति, तद्वत् प्रकृतेपि द्विवचनान्ततया पति इति प्रयोगः भवति। दंपति इति शब्दात् औ इति प्रत्ययः आगच्छति। कुतः? इतरेतरयोगद्वन्द्वः अत्र अस्माभिः आश्रितः वर्तते, अतः। एवं खलु। ततः पूर्वसवर्णदीर्घः भवति पूर्वपरयोः स्थाने। इ औ अनयोः स्थाने इ इत्येव भवति, तस्य च दीर्घः भवति दंपती। हरि इति रूपसाधनवेलायां, हरिशब्दस्य प्रथमाविभक्तेः द्विवचने हरि इति रूपसाधनवेलायाम् अस्माभिः प्रक्रिया शब्दाधिकारप्रकरणे विस्तरेण पठिता अस्ति। समीचीनम्। ततः अग्रिमम् उदाहरणं दत्तं जंपती। अत्रापि विग्रहः तथैव नास्ति, व्यत्यासः। जाया च पतिश्च, जाया अर्थात् पत्नी इति वयं जानीमः एव। जाया च पति पतिश्च, तथैव लौकिकविग्रहः अलौकिकविग्रहः। गणे पाठसामर्थ्यात् जाया शब्दस्य स्थाने जं भावः, नाम जम् इति आदेशः निपात्यते। अतः जं पति प्रथमाविभक्तेः द्विवचने जंपती इति भवति। अपि च जाया शब्दस्य एव च पूर्वनिपातः तत्र भवति गणे पाठसामर्थ्यात्। एवं खलु। अयं दंभावः अयं च जंभावः यः जाया शब्दस्य स्थाने निपात्यते,
सः वा निपात्यते नाम विकल्पेन निपात्यते तर्हि पक्षे जायापति इत्यपि भवति प्रयोगः जाया च पतिश्च जायापति इति अतः अद्य अयोध्यां प्रति सीतारामौ दंपती प्राप्तौ अथवा सीतारामौ जंपती प्राप्तौ अथवा सीतारामौ जायापती प्राप्तौ इत्येवं रूपेण तत्र उच्यते प्रयोगः अस्माभिः कर्तुं शक्यते द्विवचनान्ततया एव प्रयोगः भवति अत्र इति स्मर्तव्यम् भवतु कथयति व्याख्याता किं कथयति पाक्षिको राजदन्तादिगणः इत्यर्थः विकल्पेन निपात्यते तर्हि राजदन्तादिगणः पाक्षिकः अस्ति इत्यर्थः नाम विकल्पेन नाम एकस्मिन् पक्षे एतेषां निपातनं भवति दम जम इत्येतेषाम् इत्येतयोः अपरस्मिन् पक्षे न भवति एवं खलु अतः एतानि कार्याणि सूत्रे पाठसामर्थ्यादेव पाक्षिकत्वेन प्रवर्तन्ते विकल्पेन प्रवर्तन्ते इत्यर्थः अग्रे कथयति पत्युः अभ्यर्हितत्वेपि परनिपातश्च अचिरेण अस्माभिः एकं वार्तिकं पठिष्यते अभ्यर्हितञ्च तत्र अभ्यर्हितञ्च नाम अभ्यर्हितं नाम श्रेष्ठं पूज्यं यद्वर्तते तस्य पूर्वनिपातः भवति तर्हि अत्र कथयति पत्युः अभ्यर्हितत्वेपि नाम पतिः पूजनीयः भवति कस्यै पत्न्यै परन्तु कदा पूजनीयः भवति यदि पत्यौ तादृशाः गुणाः अपि भवन्ति तदा इति अस्माकं सिद्धान्तः पतिः यदि दुष्टाचारम् आचरति तथा सुतरां तस्य पूजनीयत्वं नास्ति अस्तु भवतु सः भिन्नः विषयः सामान्येन अस्माकं भारतीयवाङ्मये संस्कृतौ पतिः यः भवति तस्मै पूज्यस्य तत्र पूज्यत्वस्य स्तरः लब्धः वर्तते नाम सः पूज्यः भवति तस्य तथा शैष्ठ्यं भवति पत्न्याः अपि शैष्ठ्यम् अस्ति तर्हि तस्य अभ्यर्हितत्वेपि परनिपातः अभ्यर्हितं यद् भवति तस्य पूर्वनिपातः भवति इति वयम् अचिरेण अग्रे पठिष्यामः अतः अत्र अभ्यर्हितत्वे तस्य गणे पाठसामर्थ्यात् परनिपातः भवति क्व दम्पती चम्पती जायापती इत्यादिषु एवं खलु अपि च इतः पूर्वं व्याख्यात्रा यदुक्तं किं पाक्षिकः राजदन्तादिगणः तत्र तु दम जम भावादि विषये पाक्षिकत्वम् अवगन्तव्यम् एवं खलु न तु पूर्वनिपात विषये इति मम भाति यतः पतिजाया अथवा पतिजाये अथवा पतिदमी अथवा पतिजमी इत्यादयः प्रयोगाः न श्रूयन्ते सूत्रान् न श्रूयन्ते अतः प्रायः पाक्षिकत्वं यद् उक्तवान् एषः व्याख्याता तत् पाक्षिकत्वं दमजम भावाद्यादेशनिमित्तं दमजमाद्यादेशनिमित्तं कथितवान् इति भाति यतः तदेव पतिदमी पतिजमी अथवा पतिजाये इत्यादयः प्रयोगाः सूत्रान् न श्रूयन्ते श्रूयन्ते इति यदि केनापि उच्यते तर्हि प्रदर्शनीयः क्व व्यवहृताः केन शिष्टेन व्यवहृताश्च इति अस्ति विषयः भवतु अग्रे कथयति किम् आकृतिगणोऽयम् इति मूले उक्तम् अयम् आकृतिगणः वर्तते
कथयति वृत्तौ तु कृत्स्नोऽयं गणः पठितः। वृत्तौ, वृत्तिः नाम क्वा? वृत्तिः नाम काशिका वृत्तिः इति खलु। तत्र तु अयं समग्रोऽपि गणः पठितः इति कथयति। पश्यामः, पठितः वा न वा इति। एकवारं काशिकां पश्यन्नस्मि। सत्यं सत्यं सत्यं। काशिकां यदि भवन्तः पश्यन्ति, राजदन्तादिषु परमिति गणं यदि पश्यन्ति, तर्हि तत्र राजदन्तः अग्रेवणम् इत्यतः आरभ्य गुणवृद्धि वृद्धिगुणौ इति एतावत् पर्यन्तं सर्वोऽपि गणः वृत्तिकारेण मूले एव पठितः वर्तते। नाम तत्र अस्य गणस्य आकृतिगणत्वं तेन नोक्तं वर्तते। तत्र निश्चिताः सर्वेपि कृत्स्नाः शब्दाः तत्र निश्चिताः कृत्स्नाः शब्दाः तत्र पठिताः वर्तन्ते। अत्र तु उच्चम् अवदन्नस्ति एषः कः? दीक्षितः। अयम् आकृतिगणः वर्तते। नाम एवं जातीयकान् अन्यान् अपि प्रयोगान् अत्र वयम् अन्तर्भावयितुं शक्नुमः इत्यर्थः। एवं खलु इति एतावान् विषयः अस्मिन् सूत्रे वर्तते। इतोपि रिक्ते काले उपविश्य वयं राजदन्तादिगणे पठितानां शब्दानां पूर्वनिपात परनिपातादि विषये तत्र चिन्तनं कर्तुं शक्नुमः। व्यवहारे च तान् शब्दान् प्रयोक्तुं शक्नुमः। लेखनव्यवहारे वा अथवा वाचिके व्यवहारे वा अथवा गद्यपद्यादिलेखनव्यवहारे वा भवतु नाम। इदानीं वयम् अग्रिमं सूत्रं पश्यामः। अग्रिमं सूत्रं भवति तावत् द्वन्द्वे घि खलु। तत्र द्वन्द्वे इति सप्तमी विभक्तेः एकवचनं भवति। घि इति नपुंसकलिङ्गे प्रथमाविभक्तौ एकवचने भवति। उपसर्जनं पूर्वम् इत्यतः पूर्वमित्यनुवर्तते। अतः कथयति व्याख्याता किं पूर्वमित्यनुवर्तते इति। तदाह पूर्वं स्यादिति सूत्रार्थं कथयति किं द्वन्द्वे घिसंज्ञं पूर्वं स्यात्। द्वन्द्वे यत्र द्वयोः पदयोः मध्ये द्वन्द्वसमासः क्रियमाणः वर्तते अथवा बहुषु वा पदेषु, तत्र घिसंज्ञा यस्य वर्तते तस्य पूर्वनिपातः भवति इत्यर्थः। इदानीं घिसंज्ञा विषये अस्माभिः शब्दाधिकारप्रकरणे विस्तरेण पठितम् आसीत्। भवन्तः जानन्ति यत् घिसंज्ञा कस्य भवति इति चेत् ह्रस्वौ यौ इकारान्त उकारान्तौ तदन्तं सखिवर्जं शब्दं घिसंज्ञं स्यात्। नाम सखिशब्दं विहाय यः ह्रस्वः इकारान्तः शब्दः वर्तते अथवा ह्रस्वः उकारान्तः शब्दः वर्तते, तादृश इकारान्तस्य तादृश उकारान्तस्य च घिसंज्ञा भवति इति अस्माभिः शब्दाधिकारप्रकरणे पठितम् अस्ति। तस्य कृते अत्र कथयन्नस्ति। नाम द्वन्द्वे यस्य घिसंज्ञा वर्तते तस्य पूर्वनिपातः कर्तव्यः इत्यर्थः। एवं खलु। अस्तु, उदाह्रियते किम् हरिहरौ इति। कथं विग्रहः? हरिश्च हरश्च हरिहरौ। एवं किल। तत्र कथयति हरिशब्दस्य घित्वात् पूर्वनिपातः। वयं जानीमः हरि इति शब्दस्य अपि च हर इति शब्दस्य च अनयोः द्वयोः शब्दयोः हरि इति शब्दस्य इकारान्तत्वं वर्तते, ह्रस्व इकारान्तत्वं वर्तते। अतः तस्य ह्रस्व इकारान्तस्य हरि इति शब्दस्य पूर्वनिपातः भवति इत्यर्थः। अतः
हर शब्दस्य पूर्वनिपातः न भवति, हरि इति शब्दस्य एव पूर्वनिपातः भवति। अतः हरिहरौ इति तत्र उच्यते। वृत्तिकारेण तु, वृत्तिकारः नाम काशिकाकारेण तु तत्र उदाहृतं किं, पटुश्च गुप्तश्चेति, पटुगुप्तौ, तत्र पटु इत्यस्य उकारान्तत्वात् तत्र घिसंज्ञा भवति, अतः पटु इत्यस्य पूर्वनिपातः भवति। एवमेव मृदुगुप्तौ, मृदुश्च गुप्तश्च मृदुगुप्तौ इति वृत्तौ इदम् उदाहरणद्वयम् उदाहृतम्। पटुगुप्तौ मृदुगुप्तौ भवतु। इदानीमत्र कश्चन विचारः अग्रे क्रियमाणः वर्तते। अग्रे उच्यमानस्य वक्ष्यमाणस्य वार्तिकस्य पूर्वपक्षः अथवा अवतरणिका उच्यमाना वर्तते, व्याख्यात्रा। तत्पठनीयं। किं कथयति? ननु हरिहरगुरवः इति कश्चन प्रयोगः इत्यत्र गुरुशब्दस्यापि घित्वात् पूर्वनिपातः स्यात्। एवं खलु? हरिहरगुरवः, हरिश्च हरश्च गुरुश्च, एवं खलु? यतः अनेकं सुबन्तं चार्थे वर्तमानं समस्यते वा समस्यते इति अस्माभिः पठितमेव अस्ति। अतः द्वयोः एव तत्र समासः भवति इति तु नास्ति, अनेकस्यापि समासः भवितुमर्हति, एवं खलु? अतः हरिहरगुरवः इत्यत्र गुरुशब्दस्यापि घित्वात्, नाम गुरुशब्दः यः अस्ति तस्यापि घिसंज्ञा अस्ति। कुतः? ह्रस्व उकारान्तत्वात्। हरिशब्दः यः अस्ति तस्यापि घित्वं वर्तते। कुतः? ह्रस्व इकारान्तत्वात्। अतः उभयोः घित्वं वर्तते। अतः गुरुशब्दस्यापि पूर्वनिपातः स्यात् इत्यत आह। किमाह इत्येतत् कथयति। अनेकेति वार्तिकमस्ति मूले, पश्यन्तु। अनेकप्राप्तौ एकत्र नियमः अनियमः शेषे इति। कः अर्थः इति चेत् आदौ वार्तिकस्य पदच्छेदं पश्यन्तु। अपि च यः पक्षः आरब्धः वर्तते, या अवतरणिका अस्माभिः बद्धा उपनिबद्धा वर्तते, श्रुता वर्तते अधुनैव, या समस्या आरब्धा वर्तते तामपि बुद्धौ स्थापयन्तु, वार्तिकस्य अपि अर्थं पश्यन्तु। किं कथयति? अनेकप्राप्तौ, अनेकस्य प्राप्तिः, अनेकप्राप्तिः, तस्याम् अनेकप्राप्तौ एकत्र नियमः। एकत्र इति अव्ययं भवति। एकत्र नाम एकस्मिन् स्थाने अथवा एकत्र एकस्मिन् पदे नियमः। अनियमः शेषे। अनियमः नाम न नियमः, अनियमः। शेषे अवशिष्टः यः भागः तत्र अनियमः। एकत्र नियमः भवति, शेषे तु अनियमः भवति। शेषः नाम कः? तत्सर्वं वयम् उदाहरणं दृष्ट्वा स्फुटीकरिष्यामः। वार्तिकस्य अर्थं कथयति। किं कथयति? व्याख्यातारं पश्यन्तु। अनेकस्य घिसंज्ञकपदस्य द्वन्द्वप्राप्तौ सत्यां, नाम तादृशं पदं यत्र अनेकं पदं घिसंज्ञकं वर्तते। तद्वन्द्वप्राप्तौ सत्याम् एकस्य घिसंज्ञकस्य पूर्वनिपातनियमः खलु। एकस्यैव घिसंज्ञकस्य पूर्वनिपातः भवति। अग्रे कथयति शेषे अन्यस्मिन् घिसंज्ञकपदविषये पूर्वनिपातस्य विकल्पः इत्यर्थः। समीचीनम्। शेषे अन्यस्मिन् घिसंज्ञकविषये, घिसंज्ञकपदविषये नाम अवशिष्टं यद् घिसंज्ञकं पदं तस्य पूर्वनिपातविषये विकल्पः अस्ति इत्यर्थः। सः विकल्पेन प्रवृत्तिम् अर्हति इत्यर्थः। एवं खलु। तर्हि हरिः च गुरुश्च इत्यनयोः एव यदि विकल्पः, इत्यनयोः एव यदि समासः कर्तव्यः, तर्हि हरिगुरु इत्यपि भवितुम् अर्हति, गुरुहरि इत्यपि भवितुम् अर्हति।
परन्तु अत्र किञ्चित् उदाहरणं यद् वर्तते तदस्ति विलक्षणं, तत्र अस्माभिः बुद्धिः कर्तव्या वर्तते। वार्तिकस्य अर्थः अवगतः चेत् तर्हि वयम् अग्रे विचारं द्रक्ष्यामः। कथयति इदम् अल्पाचतरमिति सूत्रे भाष्ये स्पष्टम्। अल्पाचतरमिति सूत्रे भाष्ये अयं विषयः तत्र उक्तः वर्तते। कः? अनेकप्राप्तौ एकत्र नियमः अनियमशेषे इति। उदाहरणयोः तु अग्रे चर्चा करिष्यते, परन्तु केचन विचाराः अत्र इतोपि उपस्थाप्यमानाः वर्तन्ते व्याख्यात्राः। ते के विचाराः इति चेत् तान् वयं पश्यामः। कथयति, किं कथयति? जातिपक्षे तावत् आकृतिं पुरस्कृत्य सर्वासु व्यक्तिषु तत्तच्छास्त्राणि सकृदेव प्रवर्तन्ते सकृच्छ्रुतत्वात् न तु प्रतिव्यक्ति। अस्तु, अस्य एतासां पङ्क्तीनां समन्वयादपि पूर्वं शब्दानां पक्षद्वयविषये किञ्चित् चर्च्यते, किञ्चिदिव चर्च्यते। विशेषेण तु शब्दानां द्विविधस्य धर्मस्य तत्र महाभाष्ये विस्तरेण विचारः क्रियते। तत्रापि पस्पशान्निके विस्तरेण विचारः क्रियते। तत्र शब्दानां द्विधा स्वीकारः भवति, अथवा द्विधा तेषाम् अस्तित्वं भवति। अथवा अस्मिन् व्याकरणशास्त्रे शब्दानां द्विधा पक्षः स्वीक्रियते, जातिपक्षः व्यक्तिपक्षश्च। शब्दानां जातिपक्षः कश्चन विषयः वर्तते, व्यक्तिपक्षः कश्चन विषयः वर्तते। जातिपक्षः नाम यथा अ इति वर्णः वर्तते, स्वरः वर्तते, तर्हि तस्मिन् अकारे अत्वं भवति, तद् अत्वमेव जातिः। एवं खलु? अतः सूत्रे क्वचित् एकस्य अकारस्य ग्रहणे सति, अथवा सूत्रे क्वचित् नियमे सति एकस्य अकारस्य ग्रहणेन सर्वेपि अवर्णाः गृहीताः भवन्ति। क्व? लक्ष्येषु विद्यमानाः अवर्णाः। उदाहरणाय तत्र आद्गुणः इत्युच्यते। तर्हि आद्गुणः किं कथयति? अवर्णात् अचिपरे पूर्वपरयोः स्थाने गुण एकादेशः भवति इति कथयति। तर्हि तत्र आद्गुणः इत्यत्र यः अकारः पठितः पञ्चम्यन्तत्वेन यत् श्रूयते तस्य जातिपक्षः आश्रीयते। जातिपक्षम् आश्रित्य तादृशः अकारः यत्र कुत्रापि शते वा उदाहरणेषु सहस्रे उदाहरणेषु वा अथवा लक्षशः उदाहरणेषु वा तत्र सः अकारः तेन एकेन एव अकारेण गृहीतः भवति। कथं गृहीतः भवति चेत् जातिपक्षमादाय। यथा तत्र तस्मिन् अकारे जातिः का? अत्वं। तदेव अत्वं सर्वत्रापि भवति इति कृत्वा व्यक्तिपक्षः क्वचित् स्वीक्रियते, तस्यापि भिन्नानि प्रयोजनानि सन्ति। व्यक्तौ तत्र शब्देषु विद्यमानः अकारः पृथक् पृथक् व्यक्तित्वेन गृह्यते। तस्य पृथक् पृथक् व्यक्तिः, पृथक् आकारः तत्र पृथक् पृथक् रूपेण गृह्यते। अतः एवं रीत्या शास्त्रे जातिपक्षः व्यक्तिपक्षः इति पक्षद्वयमादाय अपि कार्याणि क्रियन्ते। प्रकृते तत्सम्बद्ध इव विचारः कश्चन क्रियमाणः वर्तते। वस्तुतः सम्बन्धः तु प्रकृते एतेन सह एव वर्तते, अस्माकं द्वन्द्वे घी इति सूत्रेण सह एव वर्तते। तत्रापि वयं यत्र अनेक घीसंज्ञकाः शब्दाः प्राप्ताः भवन्ति तेषां सन्दर्भे किं कर्तव्यं, तस्य पूर्वनिपातः भवतु
इति अस्मिन् विचारे वयं स्मः। तत्र यद्यपि वार्तिकेन उक्तमेव अनेकप्राप्तौ एकत्र नियमः, नाम एकत्र तु नियमः भवति। नाम अनेकस्य घिसंज्ञकस्य द्वन्द्वप्राप्तौ सत्याम् एकस्य घिसंज्ञकस्य पूर्वनिपात नियमः भवति इति। शेषे अन्यस्मिन् घिसंज्ञकपदविषये पूर्वनिपातस्य विकल्पः भवति इत्यर्थः। तस्य उदाहरणेषु इतोपि स्पष्टता भविष्यति। उदाहरणद्वयं निर्मास्यते। हरिगुरुहराः इति हरिहरगुरवः इति च। ततः अपि पूर्वं कश्चन विचारः अत्र कथ्यमानः वर्तते व्याख्यात्रा। तत् श्रूयताम्, अवगम्यते चेत् प्रयासः कर्तव्यः। अन्यथा मूले वार्तिकम् उदाहरणे च तस्य सङ्गतिः, एतावन्तं विषयं तु वयं निश्चयेन एव अवगमिष्यामः, तत्र तु सन्देहो मास्तु। अस्तु, मध्ये किं कथयन् अस्ति तद् अवधानेन श्रूयताम्, निश्चयेन स्पष्टता यै स्यात्। कथयति, जातिपक्षे तावत् आकृतिं पुरस्कृत्य, नाम शब्दानां जातिपक्षः यत्र स्वीक्रियते तत्र तेषाम् आकृतिं पुरस्कृत्य, आकृतिः नाम तत्र तत्तत् जातिवताम् आकारः इत्यर्थः। सर्वासु व्यक्तिषु, नाम आकृतिं पुरस्कृत्य याः सर्वाः अपि व्यक्तयः गृह्यन्ते तासु व्यक्तिषु, जातिः आकृतिः व्यक्तिः एतत्त्रयमपि पृथक् पृथक् वस्तु वर्तते। जातिः यथा उदाहरणाय अहम् अत्र स्वीकरोमि। एका गौः अस्ति। गवी जातिः का? गोत्वम्। एवं खलु, गोत्वं जातिः वर्तते। आकृतिः का? आकृतिः नाम तस्याः आकारः। सासना भवति, खुरौ भवतः, पुच्छं भवति, स्तनदेशः भवति, शृङ्गद्वयं भवति इति आकृतिः। व्यक्तिः का? व्यक्तिः नाम गौः। व्यक्तिः गौः, आकृतिः तस्याः आकारः, जातिः तस्यां गवि विद्यमानं गोत्वम्। एवं खलु। अतः तद्वद् अत्रापि चिन्तयन्तु वर्णविषये। येषां घिसंज्ञा भवति, येषाञ्च पूर्वनिपातः उच्यमानः वर्तते द्वन्द्वे घि इत्यनेन। अत्र बुद्धिं कुर्वन्तु। किं कथयति? जातिपक्षे तावत् आकृतिं पुरस्कृत्य, नाम जातिपक्षः यदा स्वीक्रियते शब्दानां तदा तेषाम् आकारं पुरस्कृत्य सर्वासु व्यक्तिषु, नाम तेषां शब्दानां सर्वाः अपि व्यक्तयः सन्ति, ताः व्यक्तयः तासु तत्तच्छास्त्राणि सकृदेव प्रवर्तन्ते। तानि शास्त्राणि एकवारमेव प्रवर्तन्ते। कुतः? सकृच्छ्रुतत्वात्। एकवारमेव तेषां शास्त्राणां श्रवणेन, यथा द्वन्द्वे घि इत्यस्य एकवारमेव श्रवणं कृतं वर्तते, जायते। एवमेव शेषोऽघ्यसखि इति घिसंज्ञाविधायकस्य शास्त्रस्यापि एकवारमेव श्रवणं जायते। अथ जातिपक्षे आकृतिं पुरस्कृत्य सर्वासु अपि जातियुक्तासु व्यक्तिषु तस्य शास्त्रस्य एकवारमेव प्रवृत्तिः भवति इत्यर्थः। कुतः? यतः तच्छास्त्रम् एकवारमेव पठितं भवति, तत्र एकवारमेव तस्य श्रवणं क्रियते अस्माभिः। कथयति, व्यक्तिषु तत्तच्छास्त्रस्य सकृदेव तत्तच्छास्त्राणि सकृदेव प्रवर्तन्ते, नाम एकवारमेव प्रवर्तन्ते। समीचीनं। न तु प्रतिव्यक्ति। प्रतिव्यक्ति गत्वा तस्य शास्त्रस्य पुनः पुनः प्रवृत्तिः न भवति खलु। एकवारमेव शास्त्रम् उच्यते। प्रतिव्यक्ति गत्वा तस्य पुनः तत्र वारद्वयं वारत्रयम् अथवा पुनः तस्य पाठानन्तरं पुनः तस्य प्रवृत्तिः करणीया। पुनः हरि इत्यस्य घिसंज्ञां वक्तुम् एकवारं द्वन्द्वे अस्य पूर्वनिपातार्थं द्वन्द्वे घीति वक्तव्यं, पुनः गुरु इत्यस्य पूर्वनिपातार्थं पुनः द्वन्द्वे घीति वक्तव्यं। न, द्वन्द्वे घी तु एकवारमेव उच्यते खलु। तर्हि उच्यते न तु प्रतिव्यक्ति। प्रतिव्यक्ति तानि शास्त्राणि न प्रवर्तन्ते, परन्तु शास्त्राणि तु सकृदेव प्रवर्तन्ते जातिपक्षं पुरस्कृत्य। यदि प्रतिव्यक्ति अपि तानि शास्त्राणि प्रवर्तन्ते इति यदि कथयामः,
व्यक्तिपक्षम् आश्रित्य यदि कथयामः, एतावता गतपङ्क्तौ अस्माभिः जातिपक्षम् आश्रित्य एव विचारः कृतः वर्तते। व्यक्तिपक्षम् आश्रित्य यदि कथयामः तर्हि कथयति तथा सति प्रतिव्यक्त्यावृत्तिप्रसङ्गात् इति। नाम प्रतिव्यक्ति तस्य शास्त्रस्य आवृत्तिः कर्तव्या स्यात्, तेन तु गौरवं स्यात्, तथा तु न भवति। अतः जातिपक्षे तत्र शास्त्रं सकृदेव प्रवर्तते, एकवारमेव प्रवृत्त्या सर्वत्र तेन विधानं क्रियते इत्यर्थः। अस्तु, अस्य विचारस्य किं प्रयोजनं, किमर्थम् अत्र एतं विचारं वदन्नस्ति चेत् कथयति अग्रे। ततश्च अनेकघिसंज्ञकसमवाये, नाम यत्र अनेकः शब्दः घिसंज्ञकः सम्प्राप्तः वर्तते तस्य समवाये एकस्य घिसंज्ञकस्य पूर्वनिपाते सति केन द्वन्द्वे घि इति पुनः शास्त्रं न प्रवर्तते, पुनः तस्य शास्त्रस्य प्रवृत्तिः न भवति। इदं च कदा सम्भवति, यदा तत्र जातिपक्षः शब्दानाम् अस्माभिः स्वीकृतः भवति। एवं खलु। पुनः शास्त्रं न प्रवर्तते, कथयति अग्रे सकृत् प्रवृत्त्या एव शास्त्रस्य शान्ताकाङ्क्षत्वात्। एवं खलु। नाम सकृत् प्रवृत्त्या एव शास्त्रस्य एकवारं प्रवृत्त्या एव शान्ताकाङ्क्षत्वं भवति। नाम शान्ता आकाङ्क्षा यस्य सः शान्ताकाङ्क्षः, तस्य भावः शान्ताकाङ्क्षत्वम् इति। एवं खलु। अतः एकवारं प्रवृत्तिः जाता चेत् जाता, पुनः तस्मिन् एव स्थाने पुनः तत्र अन्यस्य कृते अपि घिसंज्ञाम् अन्यस्य अपि पूर्वनिपातार्थं द्वन्द्वे घि इत्यस्य प्रवृत्तिः स्यात् इति कृत्वा पुनः तत् शास्त्रं तत्र न प्रवर्तते, सकृदेव प्रवर्तते, एकवारमेव प्रवर्तते। परन्तु अयं विचारः शब्दानां जातिपक्षमाश्रित्य। व्यक्तिपक्षे तु यदि शब्दानां व्यक्तिपक्षः आश्रितः तदा तु तत्शास्त्रं पुनः पुनः तत्तद् व्यक्तिम् आदाय पुनः पुनः प्रवर्त्स्यति, तस्य प्रवृत्तिः पुनः पुनः भविष्यति, पुनः पुनः तस्य शास्त्रस्य आवृत्तिः कर्तव्या भविष्यति। स च व्यक्तिपक्षः अत्र न स्वीक्रियते। कुतः न स्वीक्रियते, कथयति व्यक्तिपक्षस्तु नेह आश्रीयते, अत्र न आश्रीयते। कुतः, लक्ष्यानुरोधादित्याहुः। लक्ष्यानुरोधात् अस्माकं लक्ष्यं तत्र एतादृशमेव अपेक्षितं यत् सकृत् प्रवृत्त्या एकवारं यस्य पूर्वनिपातः जातः तावता एव तस्य शास्त्रस्य शान्तिः, तावत् तत्रैव तच्छास्त्रं तिष्ठति। क्व तच्च कदा सम्भवति, जातिपक्षे। अतः हरिश्च गुरुश्च इत्यत्र हरि इत्यस्य सकृत् द्वन्द्वे घि इत्यनेन पूर्वनिपातः कृतः, तर्हि समाप्तम्। पुनः तत्र गुरु इत्यस्य पुनः द्वन्द्वे घि इत्यनेन पूर्वनिपातः न भवति। यदि अस्माभिः एकस्मिन् समये हरि इत्यस्य पूर्वनिपातः कृतः तर्हि, यदि वयम् आदावेव गुरुशब्दस्य पूर्वनिपातं कुर्वन्तः स्मः तर्हि गुरु इत्यस्य एव पूर्वनिपातः, हरि इत्यस्य न। वयं प्रथमतया कस्य पूर्वनिपातं कुर्वन्तः स्मः द्वन्द्वे घि इत्यनेन, तस्य पूर्वनिपातानन्तरं तच्छास्त्रस्य तत्रैव स्थितिः जायते, अवस्थितिः जायते। पुनः अपरस्यापि पूर्वनिपातार्थं तच्छास्त्रं न प्रवर्तते इत्यर्थः। एवं खलु। इति कश्चन विचारः शेखरग्रन्थस्थः अत्र उक्तः। भवन्तः पुनः पुनः पठनेन अत्र चिन्तनं कर्तुं शक्नुवन्ति। विशेषेण तु अयं विचारः तत्र भाष्यस्य पस्पशान्यकं पठित्वा स्फुटः भवति। यतः तत्र शब्दानां जातिपक्षमादाय व्यक्तिपक्षमादाय महान् कश्चन विचारः कृतः वर्तते। जातिपक्षमादाय सूत्राणां प्रवृत्तिं कृत्वा तत्र बहूनि प्रयोजनानि स्वीकृतानि वर्तन्ते। एवमेव व्यक्तिपक्षमादाय अपि सूत्राणां प्रवृत्तिं स्वीकृत्य तत्र भिन्नानि भिन्नानि प्रयोजनानि उक्तानि सन्ति। कः पक्षः गरीयान्, कः पक्षः तत्र प्राधान्येन स्वीक्रियते इत्यपि चर्चा प्रौढग्रन्थे एव क्रियते।
प्रकृतेः व्याख्यात्रा उक्तम् इति कृत्वा किञ्चित् समन्वयनम् आसां पङ्क्तीनां मया कृतम्। भवतु, इदानीम् उदाहरणे प्रविशामः। कथयति हरिहरगुरवः इति तु अन्यद् उदाहरणं कथयति। पूर्वं किं हरिगुरुहराः इति। तर्हि तत्र हरिगुरुहराः इत्यत्र हरिश्च गुरुश्च हरश्च एवं वस्तुतः विग्रहः भवति। तर्हि तत्र एतेन वार्तिकेन किम् अनेकप्राप्तौ एकत्र नियमः। तस्य अर्थः कः पठितः अस्माभिः पश्यन्तु। अनेकस्य घिसंज्ञकस्य द्वन्द्वप्राप्तौ सत्याम् एकस्य घिसंज्ञकस्य पूर्वनिपातः भवति इति खलु, न तु द्वयोः अपि पूर्वनिपातः इति। द्वयोः पूर्वनिपातः न च सम्भवति। एकस्य घिसंज्ञकस्य पूर्वनिपातनियमः भवति, हरि इत्यस्य वा गुरु इत्यस्य वा। अपरः कः विषयः उक्तः वार्तिके, अनियमः शेषे। शेषे अन्यस्मिन् घिसंज्ञकपदविषये पूर्वनिपातस्य विकल्पः इत्यर्थः। तत्र अनियमशब्दः विकल्पार्थे उच्यते। यथा हरिहरगुरवः इति कथयति, हरगुरुशब्दयोर्न नियमः इति भावः। नाम एकवारं यदि कश्चन घिसंज्ञकः पूर्वं निपातितः, ततः अवशिष्टः यः अस्ति घिसंज्ञकः शब्दः, तेन सह अघिसंज्ञकः शब्दः कश्चन अन्यः यदि उपात्तः वर्तते उदाहरणे, तर्हि तत्र घिसंज्ञकस्य पूर्वनिपाते अनियमः वर्तते, नाम विकल्पेन पूर्वनिपातः भवति इत्यर्थः। अतः हरिहरगुरवः इत्यपि भवितुम् अर्हति, हरिगुरुहराः इत्यपि प्रयोगः भवितुम् अर्हत्येव। एवं खलु। तत्र वृत्तिकारेण यानि उदाहरणानि दत्तानि तानि अहं वदामि भवतां कृते। सः उदाहृतवान् पटुगुप्तौ। पटु इति घिसंज्ञकः, तस्य पूर्वनिपातः। एवं मृदुगुप्तौ, मृदु इति शब्दस्य घिसंज्ञा, अतः पूर्वनिपातः। एतदुदाहरणद्वयं मया पूर्वमपि उक्तमासीत्। अग्रे किं कथयति, अनेक प्राप्तौ एकस्य नियमः शेषे त्वनियमः इति उक्त्वा काशिकाकारः अपि तत्र कथयति पटुमृदुशुक्लाः इति। अपि च पटुशुक्लमृदवः। तत्रापि एकवारम् एकस्य घिसंज्ञकस्य पूर्वनिपातः कृतः तेन, कस्य, पटु इत्यस्य। पटु इत्यस्यापि भवितुमर्हति, मृदु इत्यस्यापि, क्लेशो नास्ति। परन्तु ततः परं यः अन्यः घिसंज्ञकः पठितः, तेन घिसंज्ञकेन सह तत्र अन्यदपि पदं किमपि तादृशं श्रूयते यस्य घिसंज्ञा नास्ति, तर्हि तादृशसन्दर्भे तस्य अन्यस्य अपरस्य घिसंज्ञकस्य पूर्वनिपाते तत्र अनियमः भवति, विकल्पेन अनियमः भवति, विकल्पेन तत्र तस्य पूर्वनिपातः भवति। यथा हरिश्च गुरुश्च हराश्च इत्यत्र एकस्य तु पूर्वनिपातः अस्माभिः पर्टिकुलर्ली कृतः, नाम नित्यतया कृतः, नाम हरि इति पूर्वत्वेन स्थितः, तत्र तु नियमः अस्ति, एकः कश्चन पूर्वनिपातत्वेन स्थास्यति एव। परन्तु अपरः यः तत्र घिसंज्ञकः वर्तते गुरुशब्दः, तस्य अपि च तेन सह अन्यः यः शब्दः पठितः अघिसंज्ञकः हरः इति प्रकृत उदाहरणे, तयोः मध्ये पूर्वनिपातसन्दर्भे विकल्पः अस्ति इति वार्तिकस्य अर्थः। अतः हरिगुरुहराः इत्यपि हरिहरगुरवः इत्यपि इति उदाहरणद्वयमपि भवति। एवमेव यदि चिन्त्यताम्, वयं गुरुशब्दम् आदौ निपातयामः। गुरुशब्दस्य आदौ निपातनं भवेत् वा न वा, सः विषयः भिन्नः, अग्रे पठिष्यते अस्माभिः, परन्तु निपातयामः यदि। अथवा एतत् काशिकायाः एव उदाहरणं पश्यन्तु, पटुशुक्लमृदवः। तत्र मृदुशब्दः यदि पूर्वं निपातितः, तर्हि मृदुपटुशुक्लाः इति भविष्यति। पक्षे मृदुशुक्लपटवः इत्यपि भवितुमर्हति। अतः घिसंज्ञकस्य अहं पुनः वार्तिकस्य तत्र समष्टिगतम् अर्थं कथयन्नस्मि। घिसंज्ञकस्य सकृत् पूर्वनिपाते तु नियमः भवति,
परंतु ततः परम अतिरिक्तः यदि पूर्वनिपात संज्ञकः तत्र शब्दः घि संज्ञकः शब्दः यदि तत्र अन्यः अपि वर्तते त्रिपद द्वन्द्वादिषु तर्हि तत्र तस्य घि संज्ञकस्य अघि संज्ञकापेक्षया पूर्वनिपाते वा परनिपाते वा अनियमः भवति, नियमः न भवति इति अर्थः वर्तते। अतः तत्र हरिगुरुहराः हरिहरगुरवः इत्येवम् उभयतः अपि प्रयोगाः भवन्ति इत्यर्थः। एवं किल इति एतावान् विशेषः एतत् सूत्रगतः वर्तते। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं भवति अजाद्यदन्तम् इति। सूत्रस्य पदच्छेदः द्रष्टव्यः। सूत्रे एकमेव पदं वर्तते, अजाद्यदन्तम् इत्येव। तस्य विग्रहः द्रष्टव्यः। अजाद्यदन्तम् इति प्रथमाविभक्तेः एकवचनम् अस्ति। विग्रहः द्रष्टव्यः। अच आदिः यस्य तत् अजादि बहुव्रीहि समासः भवति। अत् अन्ते यस्य तत् अदन्तम् खलु। अजादि च अदन्तम् च अजाद्यदन्तम् कर्मधारय समासः भवति। एवम् अस्मिन् सूत्रे एतत् सूत्रं प्रति अपि अत्रापि तत्र द्वन्द्वे घी इत्यस्मात् द्वन्द्वे इत्यनुवर्तते, अपि च उपसर्जनं पूर्वम् इत्यस्मात् सूत्रात् पूर्वम् इत्यनुवर्तते। अतः सूत्रार्थः उच्यते। कः सूत्रार्थः इति चेत् इदं द्वन्द्वे पूर्वं स्यात्। इदं नाम किम्? अजाद्यदन्तं नाम तादृशः शब्दः अथवा तादृशं शब्दस्वरूपम् अथवा तादृशं पदं यस्य आरम्भः केनचन स्वरेण भवति, केनचन अचा भवति, सः अजादिः स्यात्। अपि च अन्त्यः तत्र वर्णः स्वरः स्यात्। स्वरेष्वपि केवलः अकारः एव स्यात्, न तु अन्यः भिन्नः। स्वरेष्वपि केवलः अकारः एव अपेक्षितः। अतः तादृशं यत् अजाद्यन्तं वर्तते, किञ्च क्व द्वन्द्वे वर्तते, तत्र तादृशस्य अजाद्यन्तस्य पूर्वनिपातः भवति इत्युच्यते। वृत्तिकृता उदाह्रियते तत्र किम्? उष्ट्रखरम्, उष्ट्रशशाकम् इति। तर्हि उष्ट्रखरम् इत्यत्र पश्यन्तु। अजाद्यन्तं किम् अस्ति? उष्ट्र इति शब्दः वर्तते। तस्य आरम्भे उकारः वर्तते, अन्ते अकारः वर्तते। अतः तस्य पूर्वनिपातः भवति। उष्ट्रश्च खरश्च समाहारः आश्रितः प्रायः तेन, अतः उष्ट्रखरम् इति कथयति। प्रकृते तु कौमुदिकारेण उदाहरणं दत्तम्, इतरेतरयोगस्थम् उदाहरणं दत्तम्। ईशकृष्णौ, ईशकृष्णौ नाम ईशश्च कृष्णश्च। ईशसु कृष्णसु चार्थे द्वन्द्वः इत्यनेन समासः, प्रातिपदिकसंज्ञा सुब्लुक्। ईश कृष्ण इति आयाति इति लभ्यते। ईश कृष्ण इत्यत्र अधुना कस्य पूर्वनिपातः स्यात् इति जिज्ञासायाम् यत्पदम् अजाद्यदन्तं वर्तते इति चेत् वयं पश्यामः अत्र ईश इति अजाद्यदन्तं वर्तते। ईश इत्यस्य पदत्वमिति व्यवहारः भवता कुतः क्रियते इति तु न शङ्कनीयं। कुतः? यतः तत्र अस्माभिः सुपां लुक् कृतः वर्तते। अतः प्रत्ययाश्रयणेन अन्तर्वर्तिनीं विभक्तिम् आश्रित्य प्रत्ययलोपे प्रत्ययलक्षणेन पदत्वम् अस्ति एव।
अतः ईश इति यत् पदं प्रकृते वर्तते तस्य अजाद्यदन्तत्वं वर्तते। अजाद्यदन्तत्वात् अजादि कः अच् अस्ति तस्य आदौ इत्येतत् ई इति अस्ति। अपि च अन्ते अकारोऽपि वर्तते एव शकारात् परः। अतः ईश इति शब्दस्य पूर्वनिपातः भवति। अतः ईशश्च कृष्णश्च ईशकृष्णौ इति भवति। कृष्ण ईशौ इति तु न भवति। तदेव व्याख्यायां कथयति अत्र कृष्णस्य अदन्तत्वे अपि अजादित्वाभावान्न पूर्वनिपातः इति अजाद्यदन्तम् इति सूत्रस्य एकम् उदाहरणम् अस्माभिः दृष्टम्। अग्रे अवशिष्टः विचारः वार्तिकानि च अस्माभिः आगामीनि पाठे अत्र विचारयिष्यन्ते। तावता अत्रैव अस्य तृतीयस्य पाठस्य उपसंहारं कुर्मः। मङ्गलम्। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।